वन्दे नवघनश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं। वन्दे नवघनश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं। वन्दे नवघनश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं। वन्दे नवघनश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं। वन्दे नवघनश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं। वन्दे नवघनश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं। वन्दे नवघनश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं। वन्दे नवघनश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं। वन्दे नवघनश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं। वन्दे नवघनश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं। वन्दे नवघनश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं। वन्दे नवघनश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं। वन्दे नवघनश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं। वन्दे नवघनश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं। वन्दे नवघनश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं। वन्दे नवघनश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं। वन्दे नवघनश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं। वन्दे नवघनश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं। वन्दे नवघनश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं। वन्दे नवघनश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं। वन्दे नवघनश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं। वन्दे नवघनश्यामं पीतकौशेयवाससं
सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं
वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं
सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परं
वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम् वन्दे नवघनाश्यामं पीतकौशेयवाससं
सनन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृते परम्